सर्वकार्येषु माधव श्री
दुर्गतिः ओं पवित्रस्थ्यो वैष्णव्यो सवितुर्वः प्रसव उद्वनाम्य छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः तस्य ते पवित्रपदे पवित्रपूतस्य यत्कामः पुने तत्सगेयं व्रतबन्धनम् जेन बुद्धो बलिराजा दानवेन्द्रो महाबल तेन त्वामपि बध्नामि रक्ष्यमाचरमाचल श्री जगन्नाथ श्री महालक्ष्मी श्री अनंत नारायण वासुदेव प्रसाद ततो हस्ते सपंगलम् मधुसूदनः मंगलम् गरुडध्वजः माधवो हस्तो प्रक्षाल्य हृषिकेशाय नमः आर्जनमुमापहिष्ठेति मन्त्रस्य सिन्धुद्वीपऋषिः गायत्री छन्दः आपो देवता शरीरमार्जने विनियोगः ओमापहिष्ठामयो भुवस्तानोर्जे दधातनमहेरणाय तक्षसे यो वस्तिवतमोरसः तस्य भाजयते हनः उषतीरिव मातरः तस्मारङ्गमामवयस्यच्छयाय दिन्मथ आभोजन यथाचन पवित्रः पवित्रो वा सर्वावस्थां गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं स वाह्याभ्यन्तरशुचिः पापोऽहं पाप ओम गंधद्वारां दुरादर्शं नित्यपुष्टं करीश्वरीं सर्वभूतानां तामेहो बोहेस्यम् ओम श्रेष्ठते लक्ष्मीस्तपत्न्या बहुरात्रपार्श्व नक्षत्राणि रूपवशिनव्यातम् इक्ष्णं निखाणमुम्मैखाण सर्वं लोकमैखाण ओम कन्नात् प्ररोहन्ति परुषाः परुषस्परेवानुदुर्गप्रतनो सहस्रेण शतेन च ओम वदरे कण्टकीकारी सर्वशत्रुक्षयङ्करे वदरे वदते नित्यं देवहिंति देवा जन्तपितरो भवन्ति मानो मध्यारिविखादिते आशापिता शपदिते गन्धर्भ्यगुण शान्तिः पृथिवी शान्तिरापः शान्तसोदयः शान्तिर्विश्वे देवाः शान्तिर्महसाय पूर्वेमादित्याय नमः दक्षिणे मृगये नमः पश्चिमे भानवे नमः उत्तरे भास्कराय नमः अन्ये उषाय नमः नैवे विद्याय नमः वायवे प्रभाय नमः ऐशान्ये संध्याय नमः ओमवेष्टा सिद्ध्यो देवा शरणागत पालक भक्त्या समर्पयितुभ्यं द्वितीयावरणाचलं तृतीयावरणे पूर्वादिष्टदिक्षुदलमध्यं नमस्सूर्याय संताय सर्वरोग विनाशिने ममेक्षीतं फलं दत्त्वा प्रसीद परमेश्वर सर्व
सर्वन्तगदादिभ्यं शत्रुनाशय सर्वलोकेश विश्वात्मन् सर्वात्मन् सर्वदर्शक नमो भगवते तुभ्यं सर्वं विवन्द्यायुः नारायण शङ्करात्मने जय मङ्गलं देवसुतरं विशालं रत्नाभवं ते क्रमणातिरूढं दारिद्र्यदुःखक्षयकारणं च पूर्णातु मां तात्सवितुर्वरेण्यं जलमण्डलं देवगणैषु भूयः देवैस्तु देवावनमूर्तिकोविदं तं देवदेव प्रणमामि सूर्यं पूर्णातु मां तात्सवितुर्वरेण्यं जनमण्डलं ज्ञानगणात्मगम्य त्रैलोक्यपूज्यं त्रिगुणा
ఈక్షణం ప్రోక్షణం చైవ తారణం చావగుంఠనం ధేన ముద్రా మహాప్రవస్తుద్య సంస్కృతేః హరిః ఓం మాయదగ్గుం హరిః ప్రజననందే అస్తు రసవీరగ్గుం సర్వగణగ్గుం స్వస్తే ఆత్మశలి ప్రజాసలి పశుసలి లోకసన్య భయసలి అగ్ని ఓం జయ జగదీశ హరే స్వామి జయ జగదీశ హరే भक्तजनों के संकट दासजनों के संकट क्षण में दूर करे जय जगदीश हरे जो ध्यावे फल पावे मुख दिन से मन का स्वामी मुख दिन से मन का सुख संपत्ति भर आवे दुख विपत्ति दूर आवे कष्ट मिटे तन का ओम जय जगदीश हरे माता पिता तुम मेरे शरण এপটে কোনো শর্ট রুট আছে রোড শর্ট রুট ଏବେ